ब्रह्मा च अयुकीर्तिं दजान्दरुः भागदेवेनैवैनं प्रणयते ब्राह्मणार्षे उद्धरे ब्राह्मणो वै सर्वा देवताः सर्वाभिदेवतादिसमुद्धरते यावदेवैदेवतास्ता सर्वा वेदविधिब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्नं श्रीलङ्के देता एव देवता प्रेणाते ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्व जयसराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्ते ददातु ओम धनमग्निर्धनं वायुर्धनं सूर्योधनं वरुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तुते वैनदेयदोमं पिबदोमं पिबदवृत्रः सोमं धरस्य दोमिनो मध्यं ददातु सोमिनी वां शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते रोदरो रोदमानः शोभनः शोभमानः कल्याणः यमास्य वंशाभिवृद्धिरस्तु गोत्राभिवृद्धिरस्तु तदास्तु यमानस्य संकल्पित सर्वप्रयोजनेषु सर्वाटङ्कनिवृत्तिद्वारा सकल कार्य नित्येना फलसिद्धिरस्तु तदास्तु वरसिद्धिविनायक स्वामी संपूर्ण अनुग्रह कटाक्ष सिद्धिरस्तु श्रीकान्तो महान्तो ब्रह्मान्तो तदास्तु सत्या एता आसुतः सन्तो सत्याः सन्तो यजमानस्य कामाः रोचनो रोचमानः शोभनः शोभमानः कल्याणः गणपत्यनुग्रह प्रसादेन यजमानस्य संकल्पित सर्वप्रयोजनेषु सर्वाटङ्क निवृत्तिरस्तु श्रीमान्तो महान्तो गृह्णान्तो सत्या एता आशिषः सन्तु यजमानस्य कामाः